नमो भगवते वासुदेवाय। श्रीमद्भागवतमाहात्म्यम् अथ प्रथमोऽध्यायः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव। पुत्रेति तन्मयतया तरवो विनेदोस्तं सर्वभूतहृदयं मुनिमानतोऽस्मि। नैमिषे सूतमासीनम् अभिवाद्य महामतिं कथामृतरसास्वाद कुशलः शौनको अब्रवीत। शौनक उवाच अज्ञानध्वान्तविध्वंस कोटिसूर्यसमप्रभ सूताख्याहि कथासारं मम कर्णरसायनम्। भक्तिज्ञानविरागाप्तो विवेको वर्धते महान् मायामोहनिरासश्च वैष्णवेः क्रियते कथम्। यघोरे कलौ प्रायो जीवश्चासुरतां गतः क्लेशाक्रान्तस्य तस्यैव शोधने किं परायणम्। श्रेयसां यद्भवेत् श्रेयः पावनानां च पावनम्। कृष्णप्राप्तिकरं सत्स्वत् साधनं तद्वदाधुना। चिन्तामणिर्लोकसुखं सुरद्रो स्वर्गसम्पदं प्रयच्छति गुरुः प्रीतो वैकुण्ठं योगी दुर्लभम्। सूत उवाच प्रीते शौनकचित्ते ते यतो वच्मि विचार्य च सर्वसिद्धान्तनिष्पन्नं संसारभयनाशनम्। भक्त्योगवर्धनं यच्च कृष्णसन्तोषहेतुकम् तदहं ते विधास्यामि सावधानतया शृणु। कालव्यालमुखग्रासत्रासनिर्नाशहेतवे श्रीमद्भागवतं शास्त्रं कलौकीरेण भासितम्। एतस्मादपरं किञ्चिन्मनः शुद्ध्यै न विद्यते जन्मान्तरे भवेत् पुण्यं तदा भागवतं लभेत्। परीक्षिते कथां वक्तुं सभायां संस्थिते शुके सुधाकुम्भं गृहीत्वैव देवास्तत्र समागमन्। सुखं नत्वा वदन् सर्वे स्वकार्यकुशलाः सुराः कथाशा सुधां प्रयच्छस्व गृहीत्वैव सुधामिमाम्। एवं विनिमये जाते सुधाराज्ञा प्रपीयतां प्रपास्यामो वयं सर्वे श्रीमद्भागवतामृतम्। क्व सुधा क्व कथा लोके क्व काचः क्व मनिर्महान् ब्रह्मरातो विचार्येवं तदा देवञ्जासः। अभक्तां स्तां च विज्ञाय न ददौ स कथामृतं श्रीमद्भागवती वार्ता सुराणामपि दुर्लभा। राज्ञो मोक्षं तथा वीक्ष्य पुरा धातापि विस्मितः सत्यलोके तुलां बद्ध्वा तोलयत् सादरान्यज। लघून्यन्यानि जातानि गौरवेण इदं महत् तदा ऋषिगणाः सर्वे विस्मयं परमं ययुः। मेनिरे भगवद्रूपं शास्त्रं भागवतं कलौ बधाना श्रवणात् सद्यो वैकुण्ठफलदायकम्। सप्ताहेन श्रुतं चेतत् सर्वथा मुक्तिदायकं सनकाद्यैः पुरा प्रोक्तं नारदाय दयापरेः। यद्यपि ब्रह्मसम्बन्धा श्रुतमेतत् सुरर्षिणा सप्ताहश्रवणविधि कुमारेस्तस्य भासितः।
शौनक उवाच लोकविमुक्त विग्रहमुक्तस्य नारदस्य स्थिरस्य च विधिश्रवे कृता प्रीति संयोगः कुत्र ते सह सूत उवाच अत्र ते कीर्तयिष्यामि भक्तियुक्तं कथानकं सुखेन मम प्रयत प्रोक्तं शिष्यं विचार्य च एकदा हि विशालायां चत्वार ऋषयो अमलाः सत्संगार्थं समायाता दर्शुस्तत्र नारदं कुमाराऊचुः कथं ब्रह्मन्दीनमुखः कुतश्चिन्तातुरो भवान् त्वरितं गम्यते कुत्र कुतश्चागमनं तव इदानीं शून्यचित्तोऽसि गतवित्तो यथा जन तवेदं मुक्तसङ्गस्य नोचितं वद कारणम् नारद उवाच अहं तो पृथिवीं यातो ज्ञात्वा सर्वोत्तमामिति पुष्करं च प्रयागं च काशीं गोदावरीं तथा हरिक्षेत्रं कुरुक्षेत्रं श्रीरङ्गं सेतुबन्धनम् एवमादिषु तीर्थेषु भ्रममानैतस्ततः न पश्यं कुत्र विचिच्छर्म मनसन्तोषकारकं कलिना धर्ममित्रेण धरेयं वादिताधुना सत्यं नास्ति तपः शौचं दयादानं न विद्यते उदरं भरिणो जीवा वराकाः कूटभाषिणः मन्दाः सुमन्दमतयो मन्दभाग्यायुपद्रुताः पाखण्डनिरताः सन्तो विरक्ताः सपरिग्रहाः तरुणे प्रभुतागेः श्यालको बुद्धिदायकः कन्या विक्रयिणो लोभात् दम्पतीनां च कल्कनम् आश्रमा यवनैरुद्धास्तीर्थानि सरितस्तथा देवतायतनान्यत्र दुष्टैर्नष्टानि भूरिशः न योगी नैव सिद्धो वा न ज्ञानी सत्क्रियो नरः कलिदावानलेनाद्य साधनं भस्मतां गतम् अट्टशूला जनपदाः शिवशूला द्विजातयः कामिन्यः केशशूलिन्यः सम्भवन्ति कलावियः एवं पश्यन् कलेर्दोषान् पर्यटन्नवनीमं यामुनं तत्र तटमापन्नो यत्र लीला हरेरभूत तत्राश्चर्यं मया दृष्टं श्रूयतां तन्मुनीश्वराः एका तु तरुणी तत्र निषण्णा खिन्नमानसा वृद्धौ द्वौ पतितौ पार्श्वे न्यश्वसन्तावचेतनौ शुश्रूषन्ति प्रबोधन्ति रुदति च तयोः पुरः दशदिक्षु निरिच्छन्ति रक्षितारं निजं वपुः विज्यमाना शतस्त्रीभिर्बोध्यमाना मुहुर्मुहुः दृष्ट्वा दूराद्गतः सोऽहं कौतुकेन तदन्तिकं मां दृष्ट्वा चोत्थिता बाला विह्वला चाब्रवीद्वचः बालोवाच भो भो साधो क्षणं तिष्ठ मच्चिन्तामपि नाशय दर्शनं तव लोकस्य सर्वथा गहनं परम् बहुधा तव वाक्येन दुःखशान्तिर्भविष्यति यदा भाग्यं भवेद् भूरि भवतो दर्शनं तदा नारद उवाच काशी त्वं का विवोचे मानार्यः काः पद्मलोचनाः वद देवि सविस्तारं स्वस्य दुःखस्य कारणम् बालोवाच भो भो साधो क्षणं तिष्ठ मच्चिन्तामपि नाशय दर्शनं तव लोकस्य सर्वथा गहनं परम् बहुधा तव वाक्येन दुःखशान्तिर्भविष्यति यदा भाग्यं भवेद् भूरि भवतो दर्शनं तदा नारद उवाच
काशी त्वं का विवोचेमानार्जका पद्मलोचना वददे विसविस्तारं स्वस्य दुःखस्य कारणं बालोवाच भक्तिरति ख्याता इमो मे तनयो मतौ ज्ञानवैराग्यनामानो कालयोगेन जर्जरौ गंगाद्या सरितश्चेमा मत्सेवार्थं समागता तथापि न च मे श्रेयसेविताया सुरैरपि इदानीं शृणु मद्वार्ता सच्चित्तस्त्वं तपोधन वार्ता मे वितताप्यस्ति तां श्रुत्वा सुखमावह उत्पन्ना द्रविडेशाहं वृद्धिं कर्णाटके गता क्वचित् कचिन्महाराष्ट्रे गुर्जरे जीर्णतां गता तत्र घोरकलेर्योगात् पाखण्डे खण्डिताङ्गका दुर्बलां चिरं याता पुत्राभ्यां समन्दताम् वृन्दावनं पुनः प्राप्य नवीनेव स्वरूपिणी जातां युवती सम्यक् प्रेष्ठरूपा तु साम्प्रतम् इमौ तु सहितावत्र सुतौ मे क्लिश्यतः श्रमात् इदं स्थानं परित्यज्य विदेशं गम्यते मया जरठत्वं समायातौ तेन दुःखेन दुःखिता साहं तु तरुणो कस्मात् सुतो वृद्धा विमौ कुतः त्रयाणां सहचारित्वाद् वैपरीत्यं कुतः स्थितं घटते जरठा माता तरुणौ तनयाविति अतः शोचामि चात्मानं विस्मयाविष्टमानसा वद योगिनिधे धीमन् कारणं चात्र किं भवेत् नारद उवाच ज्ञानेनात्मनि पश्यामि सर्वमेतत्तवानघे विषादस्त्वया कार्यो हरिशं ते करिष्यति श्रुतोवाच क्षणमात्रेण तज्ज्ञात्वा वाक्यमुचे मुनीश्वरः नारद उवाच शृणुष्व वहिता बाले युगोऽयं दारुणः कलिः तेन लुप्तः सदाचारो योगमार्गस्तपांसि च जना अघासुरायन्ते शाक्य दुष्कर्मकारिणः यसन्तो विषीदन्ति प्रहेष्यन्ति यसाधवः दत्ते धैर्यं तु यो धीमान् स्वधीरः पण्डितो अथवा अस्पृश्यानवलोक्येयं सभारकरीधरा वर्षे वर्षे क्रमा जाता मङ्गलं नापि दृश्यते न त्वामपि सुतेः साकं कोऽपि पश्यति साम्प्रतम् उपेक्षितानुरागान्धैर्जर्जरत्वेन संस्थिता वृन्दावनस्य संयोगात् पुनस्त्वं तरुणी नवा धन्यं वृन्दावनं तेन भक्तिर्नित्यत्र यत्र च अत्रेमो ग्राहका भावान् जरामपि मुञ्जतः किञ्चिदात्मसुखेनेह प्रसुप्तेर्मन्यतो अनयोः भक्तिरुवाच कथं परीक्षिता राज्ञा स्थापितो ह्यशुचिः कलेः प्रवृत्ते तु कलौ सर्वसारः कुत्र गतो महान् करुणापरेण हरिणाप्यधर्म कथमीक्षते इमे मे संशयं छिन्दे त्वद्वाचा सुखितास्म्यहम् नारद उवाच यदिष्टस्त्वया बाले प्रेमतः श्रवणं कुरु सर्वं वक्ष्यामि ते भद्रे कस्मलं ते गमिष्यति यदा मुकुन्दो भगवान् क्ष्मां त्यक्त्वा स्वपदं गतः दिनादगलिरायात सर्वसाधनबाधकः दिष्टो दिग्विजये राज्ञादीनव शरणं गतः न मया मारणीयोऽयं सारङ्ग इव सारभुक यद्फलं न तदपसा न योगेन समाधिना तत्फलं लभते सम्यक् कलौ केशवकीर्तनात् एकाकारं कलिं दृष्ट्वा सारवद्हारनीरसं विष्णुरातः स्थापितवान् कलिजानां सुखाय च
कुकर्माचरणात् सार सर्वतो निर्गतो अधुना पदार्थाः संस्थिता भूमौ बीजहीना तुषायता विप्रैर्भागवती वार्ता गे गे जने जने कारिता कणलोभेन गतः सारस्ततो गतः अत्युग्र भूरिकर्माणो नास्तिकारौरवाजना देवि तिष्ठन्ति सर्धेषु तीर्थसारस्ततो गतः काम क्रोध महालोभ तृष्णा व्याकुलचेतसा देवि तिष्ठन्ति तपसि तपसारस्ततो गतः मनसश्चाजयाल्लोभात् दम्भात् पाखण्डसंशयात् शास्त्रानभ्यसनाच्चैव ध्यानयोगफलं गतम् पण्डितास्तु कलत्रेण रमन्त्रे महिषा इव पुत्रस्योत्पादने दक्षा मुक्तिसाधने नहि वैष्णवता कुत्र सम्प्रदाय पुरःसरा एवं प्रलयतां प्राप्तो वस्तुसारस्थले तले अयं तु युगधर्मो हि वर्धते गजदूषणम् अतस्तु पुण्डरीकाक्ष सहते निकटे स्थितः सूत उवाच इति तद्वचनं श्रुत्वा विस्मयं परमं गता भक्तिरुचे वचो भूयः श्रूयतां तच्च शौनक भक्तिरुवाच षोडशे त्वं हि धन्योऽसि मद्भाग्येन समागतः साधूनां दर्शनं लोके सर्वसिद्धिकरं परम् जयति जगति मायां यस्य कायाधवस्ते वचनरचनमेकं केवलं चाकलय्य ध्रुवपदमपि यातो यत् कृपातो ध्रुवोऽयं सकलकुशलपात्रं ब्रह्मपुत्रं नतास्मि कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः कृष्णाय वासुदेवाय देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवत महात्म्ये भक्ति नारद समागमो नाम प्रथमः। श्रीकृष्णार्पणमस्तु। बाबा बजरंगबली की जय जय जय। हरि ओम तत्सत्।